क्रमेण सर्गे परिवर्धमाने कदापि दिव्यासनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रभेदिरे मारुतमन्दिरेश मनोज्ञैः श्रेयसकाननाद्यैः अनेकवापी मणिमन्दिरैश्च अनूपमं तं भवतो निकेतं मुनीश्वरा प्रापुरतीतकक्ष्याः भवद्दिदृक्षून् भवनं विविक्षून् त्वास्तौ जयस्तान् विजयोऽभ्यरुन्धा तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवां दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोस्त्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष गगेश्वरां सार्पितचारुबाहुः आनन्दयंस्तान् अभिराममूर्त्या प्रसाद्य कीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथौ अथ पार्षदौ तौ सम्भ्रमयोगेन भवैस्त्रिभिर्माम् उपेतमित्यातकृपं न्यगादीः त्वदीयभृत्यावत काश्यपातौ सुरारिवीरा उदितौ दिदौ त्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमा विमान्यो हिरण्यपूर्वः कशिबुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नादमशेषलोकं रुषाण्यरुन्धा निसवासनान्धौ तयोर्हिरण्याक्ष महासुरेन्द्रो रणाय धावन् अनवाप्तवैरी भवत्प्रियां क्ष्मां सलिले निमज्य चचार गर्वात् विनदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेषयंस्त्वां भक्तैगदृश्य सकृपानिधे त्वं निरुन्धि रोगान् मरुदालयेश सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।